अच्युताष्टकम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिम्। श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम्। इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्धदे। विष्णवे जिष्णवे शङ्किने चक्रिणे रुक्मिणी रागिणे जानकी जानये। वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने ते नमः। कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजिता श्रीनिधे। अच्युतानन्द हे माधवादोक्षजा द्वारकानायक द्रौपदी रक्षका। कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजिता श्रीनिधे। अच्युतानन्त हे माधवादोक्षण माधवादोक्षज द्वारकानायक द्रौपदी रक्षक। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं। राक्षसक्षोभितः एतया शोभितः दण्डकारण्यभो पुण्यता कारणम्। लक्ष्मणेनान्वितो वानरैः सेवितो गस्तसम्पूजितो राघवः पातु माम्। धेनुकारिष्टको निष्टकृद्वैशिनां केशिघा कंसहृद्वंसिका वादका। पूतना कोपकः सूरजाकेलनः बालगोपालकः पातु मां सर्वदा। विद्युद्योतवत्स्फुरत्कासनं प्रावृढं गम्भदोत्तल्ललोत्सर्जितम्। वन्यया मालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजातं भजे। कुञ्चितैः कुन्तलैर्भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयो। हारकेयूरकं कङ्कणप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युताष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषं तत्सुहम्। वृत्ततः सुन्दरं वेद्यविस्तम्बरं तस्य वस्यो हरिध्यायते सत्तरम्। इति श्रीमदच्युताष्टकम्।